दिक्कालाद्यनवच्छिन्नानन्तचिन्मात्रमूर्तये स्वानुभूत्येकमानाय नमः शान्ताय तेजसे। कक्षा आरब्धा इति सन्देशः प्रेष्यताम्, आगच्छन्ति। इदानीम् अस्माभिः किञ्चित् अन्ये विषयाः द्रष्टव्याः सन्ति। कथासंविधानम् इति अंशः। संविधानं भवति खलु, नाम एकं किञ्चन स्वरूपं। कथासंविधानं भवद्भिः उच्यतां कथासंविधानं नाम किं? काचित् कथा दृश्यते चेत् आदौ तत्र किं भवति, कथं भवन्तः पश्यन्ति, कथायां के के अंशाः भवन्ति, भवताम् अत्यन्तम् इष्टः अंशः कः भवति, एवम्। आदौ कथायाः बैक्ग्रौण्ड्, अनन्तरं कथायाः भावपक्षः कथम्, एवम्। अनन्तरम् इतोपि समीचीनं। कथायाः प्रथमं किं पश्यन्ति? शीर्षकं। कथायाः शीर्षकमपि अस्ति, तदपि सुन्दरं। कथाशीर्षकं पश्यामः। अग्रे इतोपि कथायाः पात्राणि। कथायाः शीर्षकं, पुनः पात्राणि। इतोपि एकः अंशः अस्ति, कथाप्रवेशः। कथायां लेखकः कथं नयति। सद्यः कश्चन ज्येष्ठः प्रचारकः अस्ति, सः महाशयः क्वचित् प्रवासस्य लेखनं कृत्वा प्रेषितवान्। तत् पठन् एवम् अनुभूतवान्, अहं स्वयं तत्र प्रवासे अन्तर्भूतः अस्मि। स्वयं पठन् अहम् अन्तर्भूतः अस्मि, अहमेव तत्र प्रवसन् अस्मि। तेषु शिलाखण्डेषु ममैव पादाः प्रवर्तमानाः सन्ति, अहं तत्र शिलायाः सिंहम् अहं स्पृशन् अस्मि। एवं भावः उत्पन्नः। एतादृशी लेखनशैली अपेक्षिता। तत्र तादात्म्यम् इति उच्यते खलु, तथा अंशः अपेक्षितः भवति, तथा लेखकत्वं सम्पादनीयम्। इदानीमप्यस्ति, मया तस्मै सन्देशोऽपि प्रेषितः। अत्यन्तं हृदयङ्गमा शैली, मयैव स्वयं पात्रायमाणेन पठ्यते इति। इदानीं रामायणे अत्र काचित् कला अस्ति, जानन्ति वा? ताळमद्दळे इति वयं वदामः। ताळमद्दळे स्वरूपं जानन्ति वा? कथम् इत्युक्ते प्रायः घण्टात्रयं घण्टापञ्चकम् इत्येवं सा कला भवति। वाचिककला, सम्भाषणरूपा कला। तत्र ये पात्रधारिणः भवन्ति, मित्र मध्ये अन्यव्यापाराः मा सन्तु। अन्यव्यापारः यतः कञ्चन ओघं नेतुम् इच्छामः, अतः अन्यत् किमपि भवति चेत् अस्तु। किम् इत्युक्ते तत्र ताळमद्दळे इति कला, ताळमर्दलकला किं भवति, स्वयं पात्रत्वेन भाषन्ते। कश्चन कोऽपि जनः अस्ति, देवदत्तः, सः कृष्णत्वेन भाषते, अपरः कर्णत्वेन, अपरः शल्यत्वेन, अपरः भीमत्वेन, अर्जुनत्वेन, तथा स्वयं पात्रत्वेन ते भाषन्ते। अर्जुनः एव भाषमाणः इव भवति। तत्र प्रसङ्गाः भवन्ति। प्रसङ्गाः कर्णावसानम् इति प्रसङ्गः, रामायणे चेत् श्रीरामनिर्याणम् इति प्रसङ्गः, अन्तिमप्रसङ्गः। तत्र भवन्तः शृण्वन्ति चेत् स्वयं पात्रभूताः भवन्ति। तदेकचित्ततया तेषामपि निरूपणं सुन्दरं भवति। अनन्तरं वयमपि तत्रैव तल्लीनाः भवेम। तत्र तत् कार्यस्य, नाम तत् कलाविशेषस्य तद्वैशिष्ट्यम्। एवं निरूपणकाले कथायाः शरीरमिति दृश्यते चेत् पात्रप्रवेशः इत्यपि एकः अंशः। निरूपणकाले शीर्षकं, पात्राणि, एवमेव कथाशरीरम्, आरम्भः, कथायाः प्रवेशः, पात्राणां स्वभाववर्णनम्, एकं पात्राणां परिचयः, पात्राणां स्वभाववर्णनम्, अनन्तरं पात्राणां तत्त्वं किं। सम्पूर्णरामायणे शबरीपात्रस्य तत्त्वं किम्, समग्ररामायणे विभीषणस्य तत्त्वं किम्, कुम्भकर्णस्य, विभीषणस्य, रावणस्य च भेदाः के,
गुणधर्माः के, किमर्थं तानि पात्राणि आगतानि, सहजं चिन्तयन्ति चेत् स्वयम् अवगम्यते। विभीषणस्य कुम्भकर्णस्य च भेदः कः इत्युक्ते त्रयाणामपि अन्तिमक्षणपर्यन्तं धर्मः कः इति न ज्ञातवान् रावणः। इदं मया क्रियमाणमेव समीचीनम् इति तस्य बोधः आसीत्, न वा? तस्य बोधः आसीत् रावणस्य। कुम्भकर्णस्य तथा न। कुम्भकर्णः इदं भवता आचर्यमाणम् अत्यन्तं दुष्टं नेदमाचरणीयं रावण इति सः बोधितवान्। अनन्तरं परन्तु स्वपक्षं त्यक्तुं सः न शक्तवान्। अवगम्यते वा? स्वपक्षं त्यक्तुं सः न शक्तवान्। आहत्य मम अग्रजः अस्ति इति कारणतः भवते अहं साहाय्यं करोमि, परन्तु भवता आचर्यमाणम् अत्यन्तम् अविविक्तम्, इदम् अधर्मरूपेणैव तिष्ठति इति तस्य कथनमासीत् कुम्भकर्णस्य। विभीषणस्य कथं? भवता आचर्यमाणं नितान्तं नीचम्, इदञ्च अधर्मसम्बद्धमस्य, अतः अहम् अत्र न भविष्यामि इति अधर्मं यत्किञ्चिदासीत् तत् सर्वम् अधर्मं सर्वात्मना परित्यज्य सः धर्मपक्षम् आगतः। नाम पात्रत्रितयस्य संविधानं किमस्ति इति अत्र अस्माभिः चिन्तनीयं। सः तत्र स्वारस्यांशः भवति। अन्यदेकम् अत्र शीर्षकं किमस्ति? कार्यशालायाः शीर्षकं लघुकथा लेखन वाचन कार्यशाला इत्यस्ति। लघुकथा इत्युक्ते किम्? बहवः प्रकाराः सन्ति तत्रापि। तत्र लघुकथा नाम का? सामान्यतः लघु शार्ट् स्टोरी इत्यस्य पुटमितिः का भवति? प्रायः 4-5 पुटाः वा भवन्ति, तस्य शार्ट् स्टोरी इति वदन्ति खलु। तद्विषये अग्रे हेगडे महोदयः वदिष्यति, परन्तु अत्र शार्ट् स्टोरी इतोपि अस्ति। अत्यन्तं लघ्व्यः कथाः सन्ति। किं 5 पङ्क्त्यात्मकाः कथाः भवन्ति। नानो कथाः श्रुताः वा? पुटकथाः, नानो कथाः, एवं बहुविधाः कथाः भवन्ति। अस्तु, ममापि कथाकथनम् अत्यन्तम् इष्टम्। अहं किञ्चित् कथां प्रस्तुत्यैव अग्रे कर्तव्यं करोमि। मया इदानीं किमपि निरूप्यते। अग्रे आगच्छन्तु, अग्रे आगच्छन्तु। कारणं मध्ये मध्ये एतादृशं कुर्वन्ति चेत् कष्टं भवति निरूपयितुम्। अस्तु, किञ्चित् मया निरूप्यते। एका कथा, आम्रफलस्य कथा निरूप्यते। सावधानं श्रूयतां। किमपि नास्ति तत्र। आहत्य अत्यन्तं लघ्वी काचन कथा, विनोदकणिका, परन्तु तत् निरूपणं दृश्यताम्। कश्चन बालकः सः बालकः प्रत्यहं शालां गच्छति। शालागमनकाले सः आनन्देन तत्र सर्वत्रापि पश्यति। वाटिकापि तत्र अस्ति। सा वाटिका आम्रफलानां वाटिका। बालः पश्यति, आम्रफलानि अहं खादितुम् इच्छामि इति बालकस्य मनसि इच्छा भवति। अहम् आम्रफलानि खादामि इति। परन्तु शाला गन्तव्या, अतः सः शालां गच्छति। परन्तु सः चिन्तयति, अहं शनिवासरे मध्याह्ने शाला न भवति, अहं शनिवासरे आम्रफलानि खादामि। सः शनिवासरे शालां समाप्य गृहगमनकाले गृहं न गच्छति। कुत्र गच्छति? वाटिकां गच्छति। वाटिकायां तत्र पश्यति, यजमानः नास्ति। तत्र पश्यति, यजमानः नास्ति। सर्वत्र पश्यति, यजमानः नास्ति। बालकस्य आनन्दः, धैर्यं, स्वामी नास्ति, अहम् आनन्देन गन्तुं शक्नोमि इति कः चिन्तयति? बालः चिन्तयति। बालः विचिन्त्य, B.Ed छात्राः श्रुतवन्तः वा? न खलु? श्रुतवन्तः? द्वितीयवार्षिकाः अपि न जानन्ति वा? अस्तु, बालः सानन्दम् अन्तः प्रविशति। सर्वत्रापि पश्यति, कुत्रापि स्वामी नास्ति। सः उत्तमम् आम्रवृक्षम् आरोहति। किं करोति? आरोहति। आरुह्य उपरि उपविश्य सानन्दं फलानि खादति। आम्रफलम् अवचिनोति, खादति। सर्वाणि बहूनि फलानि अवचिनोति, खादति। अनन्तरं सः चिन्तयति, गृहे पार्श्वे मित्रमस्ति।
मित्राय ददामि इति न, मित्रस्य उदरे ज्वालनं करणीयम् अतः अहं फलानि नयामि इति चिन्तयति आनन्देन विनोदेन। बालः आम्रफलानि अवचिनोति, कोशे स्थापयति। किं करोति? कोशे स्थापयति। सर्वेषु कोशेषु इदानीम् आम्रफलानि। बालः चिन्तयति अहम् अन्तिमम् एकम् आम्रफलम्, एकक्षणं सर्वान् पश्यन्तु। अस्तु, एकम् अहम् आम्रफलं खादामि, नाम सर्वेषां कौतुकं कीदृशम् इति मम आनन्दः। अन्तिमम् एकम् आम्रफलं खादामि, आम्रफलं खादित्वा अहं गृहं गच्छामि इति बालः चिन्तयति। आम्रफलम् अवचिनोति, सम्यक् खादति, बीजं अधः क्षिपति, यजमानस्य शिरसि बीजं पतति। कस्य उपरि पतति? यजमानस्य शिरसि। यजमानः पश्यति, अरे धूर्ता बालका अधः आयाहि। किं वदति? हे धूर्ता बालका अधः आयाहि। बालकस्य सर्वा शक्तिः गता, धैर्यं पातालं गतं, तस्य उत्साहः भूतलं गतः। बालकः अत्र पश्यति, यजमानः अधः राक्षसाकारः यजमानः अस्ति। यजमानस्य कोपः हिमालयाकारः अस्ति। बालकस्य भयं, बालकः भयेन कथञ्चित् अधः आगच्छति। बालकः कम्पमानः अस्ति, पूर्णतः मुखे स्वेदः, बालकस्य सर्वेषु अङ्गेषु कम्पः अस्ति, बालकस्य सर्वेषु कोशेषु आम्रफलानि सन्ति। सर्वेषु कोशेषु आम्रफलानि सन्ति। यजमानस्य कोपः आकाशं गतः। सः पृच्छति बालकं, ये धूर्ता, मम अनुमतिं विना अन्तः आगतवान्, मम अनुमतिं विना फलानि वृक्षम् आरूढवान्, फलानि खादितवान्। धूर्ता, मम संस्कृते अत्यन्तं कठोरशब्दः एकः एव, धूर्ता इति। तावदेव गुरवः वदन्ति। सम्यक् नास्ति वा? सम्यक् अस्ति, दृश्यताम्। किञ्च सः वदति, अनुमतिं विना अन्तः आगतः, मम अनुमतिं विना वृक्षारोहणं कृतवान्, फलानि खादितवान्, फलानां चौर्यं कुर्वन् अस्ति, मम शिरसि उच्छिष्टम् आम्रबीजं क्षिपति वा? भवतः पिता कुत्र अस्ति? सर्वमपि भवतः दुष्कृत्यं भवतः पितरं वदामि, भवतः पिता कुत्र अस्ति वदतु इति वदति। तदा बालः वदति, मम पिता अन्य आम्रवृक्षे अस्ति। जातं किल? एतावदेव। अत्र वस्तुतः कथायां चिन्त्यमाने सति अन्यत् बहु किमपि नास्ति, परन्तु भवद्भिः के अंशाः अत्र परिशीलिताः? अत्र कथनकाले के अंशाः, संविधाने के अंशाः परिशीलिताः? यजमानस्य भावानुगुणं, नाम कथमस्ति, मम आम्रवाटिकाम् आगतः, तेन चौर्यं कृतं बालकः, एवं सर्वभावाः भवन्ति। तस्मिन् काले ए धूर्ता इति यत् सम्बोधनं क्रियते, सः सर्वः अपि कोपरूपेण बहिर्व्यक्तः भवति, न वा? किं रसाभिव्यक्तिः नाम एतादृशम्। अनन्तरं के अंशाः? आमां, ते शब्दाः केचन अद्यैव प्रयुक्ताः। तस्य धैर्यं पातालं गतम्, उत्साहः भूसमं गतः, अनन्तरम् एतस्य कोपः आकाशं गतः। एतादृशाः शब्दाः कदाचित् अतिशयोक्तिः, एतादृशाः शब्दाः प्रसिद्धाः शब्दाः प्रयुज्यन्ताम्। तथा प्रयोगः क्रियते चेत् सर्वैः अवगम्यते। तेन इतोपि लाभः कः इत्युक्ते, अपेक्षितः, इदानीं तस्य महान् कोपः आगतः, बहु कोपः आगतः, बहु कोपः आगतः इति वदामः चेत् सुन्दरं न। तस्य कोपः आकाशं गतः आसीत्, तस्य कोपः समुद्राकारः आसीत्, एवम् उच्यते चेत् तस्य कश्चन कथनगुणः इति वयं वक्तुं शक्नुमः। इतोपि एकम्, अन्ये के अंशाः दृष्टाः?
अन्ये के अंशाः? सहजमुच्यताम्। नमन्। हा। क्रोधसमये तस्य नाम राक्षससदृशी स्वरूपं राक्षससदृशी अभवत्। तस्मिन् काले तथा भवति खलु, राक्षसाकारेण सः दृष्टः। इत्युक्ते केन तथा दृष्टः? बालकेन। बालकः ततः पश्यति, बालकः ततः पश्यति, एवमेव एषः जनः स्वामी इतः उपरि पश्यति। एतस्य पूर्णतः कोपबाणेन सह विदीर्णः स्यात्, कोपबाणेन, रूपकालङ्कारः एतादृशं प्रयुज्यताम्। एवमेव अत्र च कथम् अत्र परिशील्यमाने बालकस्यापि भीतिः। इदानीं कोपः यः दृश्यतां, बालके विद्यमानः कोपः, धैर्यम्, उत्साहः सर्वमपि अधः गतं। किं स्वीकृतं? पातालं गतम् इति स्वीकृतं। कोपः उपरि गतः, रैस्, अतः किं स्वीकृतम्? आकाश। तादृशसमीकरणानि अपेक्षितानि, तदा बहु सुन्दरं भवितुम् अर्हति। अस्तु, इतोपि के गुणाः दृष्टाः? के गुणाः दृष्टाः? बालकस्य सहजता, सः परिशील्य गच्छति, सहजस्थितिः। इदानीं दृश्यतां, पूर्णतः सर्वेषामपि अवधानम् अत्र आसीत्, सर्वेपि सानन्दं श्रुतवन्तः, न वा? एकं परिणामम् अहं वदामि। अहम् अत्र शिक्षणं परिसमाप्य कञ्चन कालं शोधकार्यार्थं प्रतीक्षा क्रियते खलु, तस्मिन् समये JCBM इति विद्यालये संस्कृत अध्यापकत्वेन कार्यं करोमि स्म। तदा मया तपोरूपेण एकं कार्यं क्रियते स्म, तस्य फलमपि वदामि। प्रतिदिनमपि तस्मिन् विद्यालये आदौ 5 निमेषात्मकं प्रत्यहं तपोरूपेण कथा कथ्यते स्म, संस्कृतेन कथ्यते स्म। तस्य परिणामं वदामि। तस्मिन् वर्षे सर्वेपि छात्राः संस्कृतेन उत्तरपत्रं लिखन्ति स्म, संस्कृतेन पूर्णतः उत्तरं लिखन्ति स्म। बोर्ड् एग्जाम् भवति खलु, तत्र परिणामान् वदामि। 99 अङ्कान् 11 छात्राः प्राप्तवन्तः। अनन्तरं 98 अङ्कान् प्रायः 9 अथवा 10 जनाः प्राप्तवन्तः। तत्र आहत्य 60 अथवा 59 छात्राः आसन्। तेषु 40 अधिकाः छात्राः 85 उपरि अङ्कान् प्राप्तवन्तः। संस्कृतकथाकथनस्य सः प्रभावः सर्वमपि तथा क्रियते स्म। इदानीम् आम्रफलस्य कथा उक्ता खलु, इयं मम अत्यन्तम् इष्टा कथा, नानास्थानेषु वदामि। मम मित्राणि जानन्ति, भवान् आम्रफलस्य कथाम् उक्तवान् वा इति पृच्छन्ति। मम बहु इष्टा कथा, मम एवं बहुधा, प्रायः इतोपि काश्चन कथाः भवन्ति। इदानीं किञ्चित् अन्यत्रापि गच्छेम। कश्चन अत्यन्तं प्रगल्भः विद्वान्, भवद्भिः भावः कथम् अनुभूयते इत्यस्य निदर्शनम्। अत्यन्तं प्रगल्भः विद्वान्, किन्तु अग्रिमवाक्यं वदन्तु। अग्रिमवाक्यम्, अत्यन्तं प्रगल्भः विद्वान् किन्तु अग्रिमवाक्यं किमपि उच्यताम्। किन्तु अभिमानी। अनन्तरं इदानीं केचन शब्दाः सन्ति, किन्तु, यद्यपि, तथापि, यदा तदा, यथा तथा, यावत् तावत्। अनन्तरम् एते सर्वेपि शब्दाः वाक्यद्वयस्य योजकाः केवलं न, एते शब्दाः भावद्वयस्यापि योजकाः। कथायाः किं ग्राहकाः एते शब्दाः भवन्ति, नाम शृङ्खलारूपेण। तदेव अत्रापि उच्यते। किमित्युक्ते इदं भवद्भिः अत्र उच्यताम्, अत्यन्तं प्रगल्भः विद्वान् किन्तु निर्धनः। अनन्तरं क्रोधी। इतोपि इदानीम् एतस्य आधारेण कथायाः वर्धनं भवति, न वा?
इदानीम् अहं किञ्चित् भावपरिवर्तनं कृत्वा वदामि। अत्यन्तं प्रगल्भविद्वान् किन्तु भेदद्वयं दर्शयामि। सः अत्यन्तं किं प्रकाण्डविद्वान् किन्तु इत्यत्र सः अत्यन्तं प्रकाण्डविद्वान् किन्तु भावद्वयमस्ति खलु। तत् कः भावः अनुभूयते? दीनता अथवा किमपि नेगेटिव् सैड् कथा भवति इति एकत्र अनुभूयते, अपरत्र महत्त्वं किमपि अत्यन्तं प्रकाण्डविद्वान् किन्तु कदापि तेन धनयाचना न कृता, किन्तु कदापि तेन एवं भावः। अत्यन्तं प्रगल्भविद्वान् किन्तु तस्य किञ्चिदिव दुरभ्यासः आसीत् इति शैल्या भिद्यते। अतः किन्तु, यदि, तर्हि, तावत्, इतोपि एतादृशाः शब्दाः ये सन्ति एते महत्त्वपूर्णाः शब्दाः। इदानीम् इयं किम् उक्तवती? निर्धनः इति कथायाः रीतिः अन्या भवति। सा उक्तवती क्रोधी इति, सः अत्यन्तं क्रोधी, तदा कथायाः नयनरीतिः अन्या भवति। आहत्य एवं तत्र कथासंविधानकाले चिन्तनीयम्। इतोपि मया तदपि उक्तं खलु, बिन्दुत्रितयं सर्वदापि अवधीयतां। श्रोता, वक्ता, कथा। श्रोता तस्य अधिकारित्वं कीदृशमिति, श्रोता, वक्ता, कथा। अन्यदेकम्, इदानीं संस्कृतसम्भाषण आन्दोलनं वयं जानीमः खलु। संस्कृतसम्भाषण आन्दोलनं, तत्र कथानां महती भूमिका अस्ति। संस्कृतसम्भाषण आन्दोलने प्रायः एतावता सहस्रशः कथाः सृष्टाः सन्ति। कथानां सुमहत् पात्रमस्ति। संस्कृतगृहमिति उच्यते, तत्र बालाः भवन्ति, लघुबालाः, तेषां विकासे कथानां महती भूमिका अस्ति। एवमेव प्रातरपि मया किञ्चिदुक्तं, शास्त्राणां रचना न हि सुलभा, शास्त्राणां निर्माणं न हि सुलभं, परन्तु कथा सर्वैः निर्मातुं शक्यते। कथा नास्ति चेदपि किञ्चित् जीवनचरित्रं निर्मातुं शक्यते, अथवा जीवनचरित्रं वा अथवा इतिवृत्तं वा किमपि निर्मातुं शक्यते। अतः भवद्भिः अपि प्रत्यहं लिख्यताम्। अन्यदेकं, विश्वासमहोदयेन उक्तं स्वान्तसुखाय इति, वस्तुतः तेनैव तत्त्वेन, यद्यपि अन्यः पठतु अथवा अभिनन्दतु इत्यादि भावाः भवेयुः, परन्तु अवश्यमिदं निवेदनं स्वान्तसुखाय, आनन्दार्थमेव लिख्यताम्। तदा अन्यविधविकाराः मनसि न भवन्ति। यत्किमपि अत्र एकं निवेदनं, कति जनाः अत्र उपन्यासान् पठन्ति, कादम्बरी उपन्यासान् पठन्ति स्वभाषया वा मातृभाषया अथवा संस्कृतेन एवं पठन्ति खलु। इदम् अभिनन्द्यते। एवं संस्कृतेनापि पठ्यताम्, संस्कृतेनापि पठ्यताम्। एकं पुस्तकं वंशवृक्षः इति कादम्बरी एस्.एल्. भैरप्प महोदयस्य अस्ति। तद् मया कथं पठितमिति वदामि। कदाचित् वंशवृक्षग्रन्थः पठितुं दृष्टवती वा? पठितवती। वंशवृक्षकादम्बरी मया पठितुम् आरब्धा, तदा आरभ्य सार्धदिनद्वयं यावत् तदेकचित्तः, तत्प्राणः, तत्सर्वस्वः, तत्परायणः एव आसम्। कथञ्चिदपि अन्यत्र मनः न भवति स्म। मम कादम्बरी पठनम् अल्पमेव, बहु न पठ्यते, परन्तु तद् यदा पठितं पूर्णतः तल्लीनः, तन्मयः आसम्। नाम तथा तेषां पात्रचित्रणं नयति। अनुभूतं वा तथा? तथैव अस्ति वंशवृक्षकादम्बरी, संस्कृतेनापि अस्ति, महाशयेन, हेगडे महाशयेन अनुवादः कृतः। तथा इतोपि कश्चन अंशः, रसपोषकत्वं। कथासु पात्राणाम् अथवा प्रसङ्गानां रसपोषकत्वम् इति अंशः अस्ति। कञ्चन सन्दर्भं वदामि, भवन्तः तस्य किञ्चित् विस्तारं कल्पयन्तु। अत्यन्तं कश्चन साम्प्रदायिकः, ज्ञायते वा? भूमिका अवगम्यतां, चिन्तयन्तु। अत्यन्तं साम्प्रदायिकः, कदापि तस्य गृहे अन्यथा आचरणानि न भवन्ति, तत्परः, सः अत्यन्तं प्रीत्या श्रद्धया सर्वात्मना तिरुपतिमन्दिरे वेङ्कटेशस्य श्रीनिवासस्य दर्शनं करोति, सर्वं करोति। इदानीं किञ्चिदिव अन्यथा कथा परिवर्तनं भवति। पूर्वं तिरुपति लाडु मध्ये किञ्चित् आमिषमिति वार्ता स्मर्यते वा?
किञ्चिदिव गतवर्षे आसीत्। तादृशः साम्प्रदायिकः परमात्मना किं धार्मिकः भगवत्सेवां कृत्वा गृहमागतः सन् सः प्रसादं वितीर्य सर्वैः सह संविभज्य प्रसादं सेवितवान्। टीवी दूरवाहिन्या वार्ता तेन दृष्टा। एवं तिरुपति लाडू मध्ये एवम् आमिषादिकं योजितम्। एषः प्रसङ्गः स्वरसतया भवद्भिः वक्तव्यः। कथमासीत् वार्ता वा सः कथं स्वीकरोति, अत्यन्तं धार्मिकस्य मनसि कथं भावः उत्पन्नः, सः किं कथयति, किञ्चिदिव एकैकं वाक्यं वदन्ति चेदपि पर्याप्तम्। तत्र कथा कदा परिवर्तते, कथा कदा परिवर्तते कदा? यदा दूरदर्शनं दूरवाणीं वा पश्यति, वार्तां यदा प्राप्नोति तावत्पर्यन्तं यः भागः अस्ति, श्रद्धया यात्रां कृत्वा भगवन्मन्दिरं गत्वा पर्वतारोहणं कृत्वा न वा, पर्वतारोहणं कृत्वा भगवत्सेवां कृत्वा सर्वमपि करोति खलु, तत्र वर्णनरीतिः एकविधा। परन्तु अनन्तरं वर्णनरीतिरस्ति खलु, तत्र वस्तुतः प्रतिपदं हृदयस्पर्शता स्यात्। किं कुर्वन्ति? किञ्चिदिव एकैकं पदं वाक्यं किमपि। नाम तस्य विश्वासः न भवति एतत् सत्यम् अस्ति वा न वा, अहं गत्वा परिशीलयामि एतत् कथं भवितुमर्हति इति वा एवं मन्यतां। सः विश्वस्तवान्, आहत्य एवं साम्प्रदायिकः एवं श्रुतं चेदपि अनुक्षणं तस्य मनसि खेदः उत्पन्नः, रोदिति इत्येव मन्यताम्। इत्येव स्वीकुर्मः कथाम्। आहत्य शरीरं मया उक्तं, साम्प्रदायिकः भगवद्दर्शनं कृत्वा गृहमागत्य संविभज्य प्रसादं सेवितवान्, अन्ते वार्ता श्रुता रोदिति इति शरीरम्। इदं भवद्भिः विशेषतः कथनीयम्। एकमहं वदामि, एकमंशं दर्शयामि। वार्ता प्राप्ता अस्ति खलु, वार्ता वज्राघातः प्राप्तः न वा? वज्राघातेन यादृशः प्रभावः जायते, यथा हृदये अथवा देहे वा सर्वात्मना अन्यथा जायते, तथा तेन प्राप्तं न वा? वार्ताशनैः सह दन्दह्यमानः जातः। इतोपि तथा अस्तु, साम्प्रदायिकः कश्चन भक्तः रोदिति, केवलं रोदिति वा? कथं रोदिति? कथं रोदिति? आहत्य रोदिति, कथं रोदिति? कथं रोदिति? कथम् इत्यस्य उत्तरं चिन्त्यताम्। कथं रोदिति? किमपि उच्यतां, यत्किमपि, तस्य उत्तरमहं कल्पयिष्यामि। सम्यक् आहत्य तथा अश्रुप्रवाहः जायते, तथा तेन रोदनं कृतं। सुन्दरम्। इदमेव पोषयितुम् अन्यत् किमपि वक्तुं शक्यते वा? इदमेव सुन्दरमागतं, तथैव अहम् अन्यद् वदामि आवश्यकं चेत्। अन्यत्र भावपोषः इति भावपोषणं तथा। रोदनं कथं क्रियते? कदाचित् रोदनं क्रियते किल? कथं क्रियते रोदनं? चित्राणि, शिलापि रोदितुम् आरब्धवती, नाम तथा तस्य भावः आसीदिति। सम्यक्। किञ्चित् अलङ्कारशैल्या कथा परिणता। यथा ग्रीवा रोदिति इति कश्चन प्रयोगः अस्ति, उत्तररामचरिते अस्ति। ग्रीवा रोदिति दलति वज्रस्य हृदयम् इत्यस्ति।
अपि ग्रीवा रोदित्यपि दलति वज्रस्य हृदयम् इति अस्ति। इदानीं दृश्यतां सः रोदिति, उच्चैः रोदिति, क्रियाविशेषणं कथं रोदिति, उच्चैः रोदिति, अनन्तरम् आक्रन्दनं नाम गगनाक्रन्दनम् इव सः रोदिति, अथवा एवं नदीरूपेण अश्रुप्रवाहः जातः तथा रोदिति। एवमेव इतोपि रसपोषणं चेत् वक्षस्ताडम् उरस्ताडं करोति वा न वा? इदं किमर्थम्? एतावत्पर्यन्तं रसपोषणं कुतः? सहजं चिन्त्यताम्, आजीवनं येन धार्मिकता आचरिता, साम्प्रदायिकता आचरिता, एतादृशं जातं चेत् एतावत्पर्यन्तम् आचरितं सर्वमपि नष्टं खलु, भस्मनि हुतं किल इति भावेन सः किं चिन्तयति? वक्षस्ताडपुरस्सरं रोदनं करोति। एवमेव सा वार्ता आगता। का वार्ता? एवं किमपि वार्ता वा वार्ता शनिः वार्ता वज्राघातः आसीत् न वा? एकैकस्य तत्रैव वर्णनं कीदृशं, रसपोषकत्वं कथम् इति बहु चिन्त्यताम्। इतोपि अनन्तरं संविभज्य सर्वैः सह आनन्देन सेवते, अत्यन्तं धन्यभावेन भगवतः दर्शनं करोति। तत्र सर्वत्रापि भवद्भिः वैशिष्ट्यं चिन्त्यतां। तथा एकम् इतोपि प्रतिभा द्वयमस्ति, भावयित्री प्रतिभा, कारयित्री प्रतिभा इत्यस्ति। यन्निर्मीयते तत्काले कारयित्री प्रतिभा इत्युच्यते। भावयित्री प्रतिभा इत्युक्ते ते अनुभवन्ति, तत्र सन्तोषम् अनुभवन्ति। तत् श्रावणेन अवधाने काव्यवाचनं भवति खलु, भावयित्री प्रतिभा इत्युच्यते। ते किं रसलीनाः भवेयुः, तथा कथावाचकत्वमपि अपेक्षितं। तथा केचन अंशाः सन्ति। अनन्तरम् इतोपि शीर्षकम् इति अंशः अस्ति। शीर्षकं कीदृशं दातव्यं? शीर्षकं शीर्षकस्य पठनेनैव कथा पठनीया इति भावः उत्पद्येत। अन्यच्च समग्रकथायाः एवं वदन्ति, ध्वनिः इति ज्ञायते वा? अलङ्कारशास्त्रे ध्वनिः इत्युच्यते खलु। प्रबन्धध्वनिः इत्यपि कश्चन ध्वनिरस्ति। सम्पूर्णे अपि वंशवृक्षोपन्यासे प्रबन्धध्वनिः इति द्वारा परिशील्यते चेत् श्रोत्रियपात्रस्य आद्यन्तं तेन यत् धर्मः आचरितः आसीत्, एतादृशम् अन्तिमक्षणे जातं खलु इत्यत्र प्रबन्धध्वनित्वेन यः अंशः प्रवहति सः अंशः सुन्दरः। एवं भवद्भिः अपि या कथा रच्यते, कथायां अन्तरङ्गे कः भावः सञ्चरति, अन्तरङ्गे कः ध्वनिः सञ्चरति। इदानीं देशभक्तिविषये काचित् कथा रचिता चेत् प्रतिवाक्यं प्रतिघट्टं प्रतिपरिच्छेदमपि देशभक्तिः अन्तरङ्गे प्रवहेत्। एतादृशं बुद्धिर्यस्य बलं तस्य समवायो हि दुर्जयः, एवमेव तस्माद्युध्यस्व भारत, एवं गीतावाक्यानि आश्रित्य सुभाषितशीर्षकाणि आश्रित्य कर्तुं शक्यते। तथा शीर्षकाणि स्वयमपि रचयितुं शक्यन्ते। कानिचित् शीर्षकाणि छन्दोबद्धानि भवन्ति चेदपि सुन्दरं, नास्ति चेत् सर्वत्रापि छन्दोबद्धता करणीया नास्ति, क्वचित् इतोपि सुन्दरतया स्वयमेव कर्तुं शक्यते। इदानीं सहजं चिन्त्यताम्, अकस्मात् इति शीर्षकं, कथायाः शीर्षकं नाम एव अकस्मात् इत्यस्ति। पूर्वापरं किमपि न ज्ञायते, अवश्यं पठित्वा नाम यच्छन्ति वा न वा? एतादृशं यच्छन्ति अकस्मात् इति, तेन पूर्णतः पठित्वैव अवगन्तव्यम्। कथायाः शीर्षकं किन्तु इति कथं भवितुमर्हति? एवमेव कथायाः शीर्षकं तथापि इत्यस्ति चेत् कथं स्यात्? तथापि तथा चिन्तनं। किञ्च आहत्य शीर्षकं यद्भवति तद् व्यञ्जकं भवेत्। व्यञ्जकम् इत्युक्ते व्यङ्ग्यार्थबहुलं स्यात्। तस्मिन् शीर्षकपदे बहवः अर्थाः स्फुरेयुः। तथा स्फुरणं जायते चेत् इदानीं गुण्डमि गणपय होळ्ळाः इति आचार्याः अलङ्कारशास्त्रे निष्णाताः ते। तैः कश्चन ग्रन्थः अनूदितः एस् एल् भैरप्प महोदयस्य
तब्बलियु नीनादे मगने। तस्य अनुवादः तैः एवं कृतः, अनाथोऽसि। अनाथोऽसि इत्यस्मिन् शब्दे चतुर्षु तेषु वर्णेषु तथा भावः अस्ति। पुण्यकोटि धेनुविषये कथा, धेनुविषये अनाथोऽसि पूर्णतः सः शब्दः, तत् पदस्य भावः पूर्णतः अपि कथायाम् अन्तरङ्गे सञ्चरति, अन्तरङ्गे सञ्चरति। तथा शीर्षकदानसमये बहुधा चिन्तनीयम्। अन्यदेकं साभिप्रायविशेषणम् इति कश्चन शब्दः अस्ति। साभिप्रायविशेषणमिति एकम् उदाहरणं ददामि। भूमिः कुप्यति इति चिन्त्यताम्। भूमिः कुप्यति, सर्वं सहापि विचुकोपभृशाय तस्मै चिराय तस्मै इति किमपि पद्यं कृतमासीत्। सर्वं सहापि भूमिः विचुकोप, अत्यन्तं कोपं क्रुद्धा। सर्वं सहापि इति कथमस्ति विशेषणं? सर्वं या सहते, सर्वमपि या सहते तादृशी अपि भूमिः तस्मिन् क्षणे कुपिता जाता, तस्मिन् क्षणे कोपं दर्शयति। तत्र अभिप्रायः कथं? सर्वं या सहते तस्याः अपि कोपः आगतः इत्युक्ते ध्वनिः कः? अत्यन्तम् अधर्माचरणं वा अत्यन्तं हीनकृत्यं किमपि जातम् इति तात्पर्यं। साभिप्रायविशेषणं सा सुन्दरी भूमिः, विशाला भूमिः, पुण्या भूमिः, दिव्या, एतादृशविशेषणानि न। विशेषणेषु अपि कश्चन तत्र स्वरसः अंशः अन्तर्गर्भितः स्यात्। तथा विशेषणानि योज्यन्ते चेत् बहु हृदयङ्गमं भविष्यति। तदपेक्षितं। साभिप्रायविशेषणं लिख्यते वा शब्दः? साभिप्रायविशेषणं शीर्षकेषु किञ्च तत्र च। शीर्षकेषु अनन्तरं कथायां पात्रपरिचयकाले, पात्रवर्णनकाले, प्रसङ्गेषु च साभिप्रायविशेषणं दातव्यम्। साभिप्रायविशेषणम्। इदानीम् अन्यदपि दृश्यताम्। समग्रभूमण्डलस्य सर्वाध्यक्षोऽपि राजा तस्मिन् क्षणे खिन्नः इति वाक्यं। सहजं वाक्यं। तस्मिन् क्षणे खिन्नः। कः खिन्नः? राजा खिन्नः। विशेषणं किमासीत्? समग्रभूमण्डलस्य सर्वाध्यक्षोऽपि राजा। तस्य अभिप्रायः कः? सः किं कर्तुं न शक्नोति, सर्वं कर्तुं शक्नोति, परन्तु तस्मिन् क्षणे सोऽपि राजा, भूमण्डलप्रभुः अपि अकिञ्चित्करः जातः, सहायरहितः जातः इत्येवं तत्र वक्तुं शक्यते। तथा सन्दर्भः चिन्तनीयः। अनन्तरम् उपनिषद्वाक्यानां शब्दाः भवन्ति खलु, तदपि शीर्षकत्वेन अभीः तथा शीर्षक। ईशावास्यमिदं कथायाः आधारेण शीर्षकं चिन्त्यताम्। क्षुद्रं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप इति एतादृशमाश्रित्य शीर्षकमाश्रित्य कथा रच्यते वा, कथां विरचय्य शीर्षकं यच्छन्ति वा? वदन्तु। किं करणीयम्? उभयमपि शक्यते वा? तत् सत्यं। कदाचित् विश्वासमहोदयः एव, तेन कश्चन ग्रन्थः रचितः। सः ग्रन्थः कः इत्युक्ते, ग्रन्थस्य नाम अनन्तरं वदामि। कस्यचित् प्रचारकस्य विषये, सङ्घप्रचारकस्य विषये पूर्णतः तेन कथा रचिता आहत्य सर्वात्मना तेन यदाश्रितं तद्विषये सर्वसमर्पणभावेन जीवितं। तादृशः कश्चन दिव्यजीवनः सङ्घप्रचारकः। नाम किं ददामि इति अन्ते चिन्तयन् आसीत् सः। एतादृशं किञ्चन जीवनम्, अद्भुतं चरितं किञ्चित् जातमस्ति, अन्ते तस्य किं नाम ददामि इति सः कांस्य शतावधानी गणेश महोदयम् एवम् अन्यान् पृच्छते स्म। सः प्रसङ्गः मया स्मर्यते। तत्र किम् इत्युक्ते, सङ्घं शरणं गच्छामि इति तेन अन्ते शीर्षकं दत्तम्। इत्युक्ते कदाचित् अन्तेपि शीर्षकं दीयते, कदाचित्
आदावपि भवितुमर्हति। तत्र इदानीं जन्मभूमिः भवति खलु, जन्मभूमिविषये सर्वात्मना प्रीतिः, तत्परता, अनन्यभावः, अभिन्नहृदयता एतादृशं भवति। तत्रैव चिरजीवनं, कुलजीवनं, परम्परया जीवनं सर्वं कृतं भवति। परन्तु यदि स्थितिः अन्या जायते तदा मृत्स्वप्नः, मण्णिन कनसु इति शतावधानी गणेश महोदयस्य पुस्तकं, मण्णिन कनसु इति। एतादृशं नाम अत्यन्तं रुचिरं भवति। इदानीं तिरुवु इति दीयते। तिरुवु किं वदामः संस्कृतेन तस्य? तिरुवु, वलनम् इत्यादि प्रयोगः क्रियन्ते। वलनं तद् दत्तं चेत् पूर्णकादम्बर्यां तस्य अन्तरङ्गे भवति। अतः शीर्षकदानं सुन्दरं स्यात्। इतोपि आहत्य कानिचित् पदानि केवलं पठामि, भवद्भिः ज्ञातानि। शीर्षकं, शरीरं, नाम मुखं, कथायाः मुखं, रसपोषकत्वं, वर्णना, वर्णना, रसमयी वर्णना, विस्तारः, कियान् विस्तारः करणीयः, मितिः का, कुत्र विस्तारः करणीयः, कथं विस्तारः करणीयः, एवं पात्रसंविधानम्। इदानीं पात्राणि, मम कथायाः मितिः 5 पुटात्मकमितिः। 5 पुटात्मके अहं 25 पात्राणि स्वीकरोमि चेत् सम्यक् भवति वा? अतः बहु सम्यक् वर्णनसामर्थ्यम् अस्ति चेत् बहु सुन्दरतया अहं कस्यचित् पात्रस्य अन्तःसत्त्वं निस्सारयितुं शक्नोमि इति यदि विश्वासः अस्ति, 2-3 पात्राणि स्वीक्रियन्ताम्। 2-3 पात्राणि स्वीकृतानि चेत् ततः अन्तरङ्गतः वयं सत्त्वं दर्शयितुं शक्नुमः। तत्र वैशिष्ट्यमस्ति। अनन्तरं सौन्दर्यम् आहत्य अन्ततो गत्वा भाषासौन्दर्यं, काव्यसौन्दर्यं, कथनसौन्दर्यम्, एवं शैलीसौन्दर्यम्, एवं एस्थेटिकल् स्टडीस् आफ् नावल् अथवा एस्थेटिकल् स्टडीस् आफ् स्टोरीस् इत्येव एकः विभागः अस्ति। लिङ्ग्वल् एस्थेटिक्स् इत्यपि अस्ति, भाषासौन्दर्यशास्त्रम् इत्यपि अस्ति। अतः सौन्दर्यकेन्द्रितपरिशीलनं, तत्र धर्मसौन्दर्यं, तत्त्वसौन्दर्यं, भाषासौन्दर्यं, जीवनसौन्दर्यं, एवं कथा बहुविधं सौन्दर्यं भवति। सत्यं शिवं सुन्दरम् इति तत्त्वमस्ति खलु, जानन्ति? एतादृशं तत्र महत्तत्त्वं भवितुमर्हति। सम्पूर्णजगति सत्यतत्त्वविषये बहुधा चर्चा भवति, सौन्दर्यविषयेपि चर्चा भवति, परन्तु भारतस्य विशेषः अत्र मङ्गलविषये चर्चा भवति। सत्यं शिवं, शिवम् इत्युक्ते मङ्गलं, मङ्गलतत्त्वस्य चर्चा भारते आधिक्येन भवति इति अत्र विशेषः। सत्यं शिवं सुन्दरम्, एवम् अत्र विशेषः। अग्रे नीतिगर्भितत्वं, कथायाः नीतिगर्भितत्वं। कुत्रापि सन्देशः कः, किमर्थं पठन्ति? इदानीं रामायणं यावद्वारं वा पठ्यतां, प्रवेशौ जायते। यदा उत्तरकाण्डस्य 11अधिकशततमः सर्गः समाप्यते, यदा वयं रामायणं परिसमाप्य विरमामः, तदा पूर्णतः कश्चन भावसंस्कारः अन्तरङ्गे भवति, अवश्यं भवति, अत्यन्तम् अवश्यं भवति। कश्चन संस्कारः अन्तरङ्गध्वनिरूपेण जातः। रामायणं 100,000,000 तस्य विशेषणं। रामायणस्य विशेषणं 100,000,000 सहजं चिन्त्यताम्। वयम् एकवारं रामायणकथां श्रुतवन्तः। इदानीं 2+2 किम्? 4 ज्ञानं खलु इदं। इदानीं पुनः पठ्यते वा? इको एणचि इति सूत्रम्, इकः स्थाने एण् स्यात् अचिसंहितायां योगे। इदं नालेड्ज् अस्ति। एकवारं सन्धिनियमः ज्ञातः चेत् पुनः पठ्यते वा? रामायणं कति शतवारं वयं शृणुमः? गीते अस्ति चेदपि शृणुमः, नृत्ये अस्ति चेदपि, जनपदकथायाम् अस्ति चेदपि, कार्टून् मध्ये, शार्ट् मध्ये, रील्स् मध्ये, यत्र क्वापि रामायणं भवतु पुनः पुनः शृणुमः, पठामः, स्वदामहे। किमर्थम्? अन्तरङ्गसत्त्वं तादृशम्, अस्माकं जीवनानि तादृशानि एव भवन्ति इति तस्य कथाविशेषस्य वैशिष्ट्यम्। आद्यन्तं तथा काचित् तत्र नीतिः गर्भिता अस्ति प्रतिपात्रं। किञ्च भावकोशः इदम् अत्यन्तं निवेद्यते। मातृभाषया वा स्यात्, संस्कृतेन वा स्यात्, साहित्यं पठ्यतां। भावकोशः, इदानीं
पूर्णतः कश्चन विज्ञानी अस्ति, सर्वात्मना यन्त्रमानवः इव जीवति, तत्पुरतः कृतं रोदनं किं सार्थकं भवति वा? सार्थकं भवति वा? भावकोशः प्रत्येकं मनुष्यस्य अपेक्षितः। कस्यचित् दरिद्रस्य, कस्यचित् दीनस्य, रोगिणः, दुःखिनः जनस्य स्थितिः यदा वर्ण्यते तदा तस्य हृदयं धृतं भवेत्, अन्तरङ्गं तस्य सृतं भवेत्। तादृशं नास्ति चेत् किं तादृशेन भावकोशेन, न वा? राक्षसस्य कस्यचित् पात्रवर्णनं क्रियते इत्युक्ते तथा भावाः अपि भवेयुः। गम्भीरः कश्चन पात्रविशेषः वर्णितश्चेत् तस्य मनसि अपि तथा भावः स्यात्, भावकोशः इति वदामः। एतत् सर्वम् अतिक्रम्य अनन्तरं समचित्तभावः तदतिरिच्य। अतः कथानिरूपणकाले एते सर्वेपि अंशाः द्रष्टव्याः सन्ति। सहजम् एकं प्रश्नं करोमि, समयोपि जायमानः अस्ति। एकं प्रश्नं करोमि, दृश्यताम् अत्र काचित् पिपीलिका अस्ति, काचित् पिपीलिका अस्माभिः पादस्थापनाय गतं, तस्मिन् क्षणे इम्मिडियेट्लि तत् क्षणे पिपीलिकायाः उपरि मया पादः न स्थापनीयः इति कथमपि एवं क्रियते किल? अनुक्षणं मनसि कः भावः आगतः आसीत्? IPC सेक्शन् 133 इति भावः आसीद् वा? धर्मप्रज्ञा आगता आसीद् वा? पिपीलिकायाः जीवः रक्षणीयः इति यः भावः मनसि उत्पन्नः, धर्मतः सा प्रज्ञा आगता। अङ्गीक्रियते वा? अङ्गीक्रियते वा? तथा तदेव निवेद्यते। अकस्मात् पिपीलिका अस्माभिः पादेन दष्टा इति मन्यताम्, अय्यो इति यः भावः आगतः, तत्र कोर्ट् केस् भवति इति भावः आगतः वा? अस्माकं धर्मः प्रत्यक्षम् अस्ति इत्यत्र इदं निदर्शनं। धर्मः एवं शरीररूपेण न दृश्यते, एवं धर्मस्य प्रत्यक्षता अस्ति, अस्ति वा न वा? इदमेव धर्मस्य स्वरूपं नाम एतादृशमेव। तदेव निवेद्यते। एतादृशनैतिकता, एतादृशी अन्तरङ्ग सत्त्वपूर्णता यदि अपेक्षते, कथा साहित्येन निर्मातुं शक्यते। कानिचित् निवेदनानि सन्ति, तानि निवेदनानि कृत्वा अहं समापयितुम् इच्छामि। बहवो हि विषयाः आगताः सन्ति। आहत्य इदं निवेदनम् एतदेव, भाषाशुद्धिः अवश्यं भवतु, भावशुद्धिः अवश्यं। कथा लिख्यतां, को वा पठति, कोऽपि न पठतु, परन्तु किमपि लिख्यताम्। अन्यदेकं, कथायाः परमप्रयोजनं किम्? किमर्थं कथा रचनीया? एकमेव वाक्यम् इदमेव अस्ति। सम्पूर्णभारते शिक्षणे नैतिकता वर्धिता चेत्, सम्यक् कथा संस्कारसम्पुष्टाः बालकाः भवन्ति चेत् बहुधा CCTV अपगच्छति। अङ्गीकुर्वन्ति वा? CCTV उद्देशः कः? स्वयमेव ते सर्वे धर्मतत्पराः जाताः चेत् CCTV अपेक्षितं वा? कथासाहित्यं यदि पुष्टं, परम्परा यदि पुष्टा, कथापरम्परा यदि पुष्टा, कथाकथनं निरन्तरं परम्परारूपेण यदि भविष्यति, क्रिमिनल् केसेस् स्वयम् अल्पायन्ते। यदि कथायाः महती भूमिका निर्मीयते, शिक्षणे सर्वत्रापि कथायाः सम्यक् प्रचारः, नैतिकतायाः सम्यक् वृद्धिः भविष्यति, स्पष्टम् अहं कथयितुं शक्नोमि, न्यायालयानां कार्यं न भवति। अङ्गीक्रियते वा? वस्तुतः कथा कथनकाले अहं स्वयम् एव उदाहरणं वदामि। बाल्ये मातामहः 70 वर्षाणि सङ्घकार्यकर्ता, तत्परः कार्यकर्ता, प्रतिदिनं कथा तेन उच्यते स्म, हरिभक्तिसारः वाच्यते स्म, मग्गी गुणनकोष्टकम् अवश्यं वक्तव्यं, गृहकार्याणि दर्शनीयानि, अत्यं पराप्रीतिः तस्य, सर्वमपि सः कारयति स्म। विरामकाले सर्वेपि वयं अग्रजाः अनुजाः सर्वेपि मिलामः स्म। तथा तेन भावकोशः निर्मितः, मातामहः तैः भावकोशः निर्मितः। इदानीमपि एवम् अन्यथा गमनं चेत् मनः नाङ्गीकरोति, किमर्थं मातामही इदं नाङ्गीकरोति इत्येव अनुक्षणं भावः आयाति। इदं ज्येष्ठाः नाङ्गीकुर्वन्ति, किमर्थम्? अन्यथा कर्तुं मनः नाङ्गीकरोति। मनसा शिक्षिताः चेत् अन्ये 100 नियमाः नापेक्षिताः इति। अन्तरङ्गसंस्कारः यदि अपेक्षितः,
अवश्यं कथासाहित्यं कर्तुम् अर्हति। भारते बालानां ध्रुवः, नचिकेताः, प्रह्लादः कीदृशाः बालाः आसन्, तथा यदि निर्माणं कर्तुम् इष्यते अवश्यं कथासाहित्यं शक्नोति। अन्यस्य एतादृशं सामर्थ्यं नास्ति। एकेपि स्युः, ते सर्वेपि सानन्दं शृण्वन्ति कथामेव। धर्मसूक्ष्माः यदि सङ्क्रमणीयाः कथाः शक्नुवन्ति, अन्यमाध्यमः नास्ति। इत्युक्ते अस्माकं भारतीयतत्त्वानि 3 kg 5 किलो 10 मीटर् अथवा 18 न्यूटन्स् एवं मानेन मातुं न शक्यानि। संस्कारतः परम्परातः एतानि तत्त्वानि अस्माभिः अवगन्तव्यानि सन्ति। एवं इतोपि मया उक्तं खलु, तादृशविवेकाः केचन अपेक्षिताः। पञ्चपुटात्मके कथाशरीरे पात्राणि कियन्ति सन्ति चेत् उत्तमं। तत्र 25 पात्राणि स्वीकृतानि चेत् सुन्दरं न भवति। अतः अनन्तरम् एकैकस्य पात्रस्य काचित् वृद्धा इति उक्तं चेत् पूर्णतः एकपुटात्मकं चिन्तयितुं सामर्थ्यम् आवश्यकं। बहुधा मम कथासु शक्तिः इत्यपेक्षया पद्यरचनायां बहुधा प्रवृत्तिर्भवति। कथायाः पद्यरचनस्य व्यत्यासः कः, भेदः कः इत्युक्ते, कथा विस्तृतसाहित्यं यावदपि अस्माभिः वक्तुं शक्यते, परन्तु पद्यरचनादिषु तत् अडकसाहित्यम् एवम् उच्यते। तत्रैव संक्षेपतः सर्वं वक्तव्यं। शब्दैः पुटाः दातव्याः भवन्ति, शब्दैः परिच्छेदाः दातव्याः भवन्ति, तावद्विचिन्त्यते तथा तदपेक्षते। तत्र तिरुपति लड्डु विषये मया उक्तं किल, तदेव अन्ते वक्तव्यं चेत् भक्तः कश्चन सम्प्रदायपरमः श्रीवेङ्कटेशे क्षणम् इति पद्यमेव रचितमासीत्। अन्ते एवमस्ति, वक्षस्ताडमहो गदच्च रुदितैः स्तन्यं हि हालाहलः। भगवतः वेङ्कटेश्वरस्य प्रसादः स्तन्यं, मातुः क्षीरमिव तेन चिन्तितमासीत्। नाम तथा खलु सर्वे भक्ताः तथा मन्यन्ते न वा? परन्तु तत्र एतादृशं जातं, स्तन्यं हि हालाहलः। ज्ञायते वा? स्तन्यं हि हालाहलः। एतादृशी स्थितिः तत्र जाता। एवं भावपोषणम् अपेक्षितम्। अवश्यं वदामि, काव्यानि पठ्यन्ताम्। अन्ते निवेदनमेतदेव, महाशयैः प्रातरः उक्तं रामायणपारायणपरम्परा इति। 16अधिक-2000तमे वर्षे फेब्रुवरी मासे पञ्चमे दिनाङ्के प्रायः अस्मिन्नेव प्रकोष्ठे, तदा प्रकोष्ठः आसीत्, रामायणपारायणम् आरब्धं। पूर्वम् अक्षरं यदा गम्यते स्म, छात्राणां विकासः, अत्र संस्थायाः विकासः, सर्वविषयेपि चर्चा भवति स्म। हेगडे महोदयेन उक्तं, भवन्तः ग्रन्थान् पठन्ति, भागशः पठन्ति, पूर्णं न पठन्ति, कोऽपि ग्रन्थः भवद्भिः पूर्णतः पठितः न भवति इति। मनसि सः विषयः अवशिष्टः, नाम उपविष्टः आसीत्। किं करणीयं? कोऽपि ग्रन्थः सर्वेषामपि सर्वछात्राणामपि प्रियः स्यात्, सर्वेषाम् अनुकूलता तस्मिन् ग्रन्थे स्यात्, अथवा सार्वजनीनः कोऽपि ग्रन्थः स्यात्, काव्यं वा स्यात्, तथा कः भवितुमर्हति इति चिन्तितं। रघुवंशकाव्यं भवितुमर्हति वा इति चिन्तितं, परन्तु रघुवंशकाव्यादिकं सुलभं न। कश्चन संस्कारः अपेक्षितः, तदनन्तरम् अवगम्यते। अनन्तरम् एवमेव अन्ये ग्रन्थाः अपि, उपनिषद्ग्रन्थाः भवन्ति वा, सर्वं चिन्तितम्। अनन्तरं तस्मिन् वर्षे शलाकास्पर्धायां सुन्दरकाण्डस्य भागः आसीत्। सुन्दरकाण्डं मया तदा पाठ्यते स्म। काचित् विद्यार्थिनी महेश्वरी इति भगिनी अस्ति, तस्याः कृते प्रायः पाठ्यते स्म। मम मनसि आगतं, वै नाट् रामायणमेव कुतः न पठेम, अस्माभिरेव न पठ्यते, कुतः न पठेम इति भावः आगतः। अनुक्षणम् उडुपवर्याः प्रातस्मरणीयाः, बहुधा तैः साहाय्यमाचरितं, बहुधा कार्याणि अत्र भवन्ति स्म। ज्येष्ठाः केचन छात्राः जानन्ति, तैः पूर्णतः अनुग्रहः कल्पितः। अनन्तरं धनसङ्ग्रहणं, छात्राणां सर्वेषामपि योगदानं, पूर्णतः अध्यापकानां तत्र दर्शनं सर्वं प्राप्तं। पुस्तकानि आनायितानि। फेब्रुवरी 5मे दिनाङ्के 16उत्तर-2000तमे वर्षे पारायणस्य आरम्भः जातः। न जाने, देशस्य नानास्थानेषु रामायणपारायणानि जातानि। अत्र राघवः अस्ति खलु, तस्य अग्रजः कार्तिकः इत्यस्ति, सः राजस्थानगुरुकुले अस्ति। तद्गुरुकुले रामायणपारायणं किञ्चित् तेन आरब्धम्। उत्तराखण्डे पारायणम् आरब्धं। कारणं, शृङ्गगिरौ कार्यं भवति चेत् तस्य राष्ट्रस्तरे तस्य प्रवृत्तिर्भवति। निवेदनम् एतदेव अस्ति, रामायणं सर्वैः अपि छात्रैः रामायणग्रन्थः प्राप्तः खलु, प्राप्तः।
उपासनाबुद्ध्या रामायणं पठ्यताम्। रामायणसंस्कारः पर्याप्तः। तेन तत् पठ्यते चेत् तावता सर्वमपि भाव जायते। भावशुद्धिः, भावकोशविस्तारः अवश्यं भविष्यति। धर्मसूक्ष्मः तत्र अस्ति। अतः तावदेव मया निवेदनं क्रियते। इतोपि महोदयस्य आगमनपर्यन्तम् अथवा विरामः आवश्यकः? आमामां कुर्मः। एवं तदेव निवेदनम्। अन्ततो गत्वा अस्मिन्नपि वर्षे कदा पारायणं? चतुर्थे, पञ्चमे, षष्ठे दिनत्रयं भविष्यति। पूर्णतो भावेन वयं पारायणे भागग्राहिणः भविष्यामः। तावत् कुर्मः। रामायणपरम्परायां पुष्टायां भारतमेव पुष्टमित्यर्थः। नमो नमः। एतावता एकघण्टाकालं यावत् व्याख्यानं भवद्भिः श्रुतं। कथायाः सन्दर्भे अनेके विचाराः एभिरुक्तं। शीर्षकनिश्चयः कथं शीर्षकं कथं निश्चेतव्यम् इत्यादि अनेके अंशाः उमामेश्वर महोदयेन अत्र प्रतिपादिताः वर्तन्ते। एतादृशविचाराः अस्माभिः अनुसन्धेयाः, अनुसरणीयाः च। विशिष्य मूल्यानां संवर्धने कथायाः प्रामुख्यं वर्तते। कस्मिंश्चित् विद्यालये प्रयोगः कश्चन कृतः आसीत्। तां कथाम् एकेन निमेषेन अहं वदामि। सर्वे चोराः भवन्ति, चौर्यं न कर्तव्यम् इत्यादि विचारः तत्र आसीत्। अतः विद्यालये कश्चन प्रयोगः कृतः मुख्य अध्यापकेन। एकस्मिन् एव पात्रे सर्वेषां कृते यावन्तः छात्राः आसन् विद्यालये तथा लेखनी एवमेव पट्टिका तत्र स्थापिता। सर्वेपि तन्मूल्यं ज्ञात्वा मूल्यं तत्र संस्थाप्य स्वीकर्तुम् अर्हन्ति, स्वीकुर्युः इति कश्चन नियमः कृतः। तत्र 5-6 जनाः एवमेव धनं न स्थापितवन्तः, लेखनीं स्वीकृतवन्तः, टिप्पणीपुस्तिकां स्वीकृतवन्तः, गतवन्तः। पुनः अपरस्मिन् दिवसे सप्ताहात् परं पुनः इत्थमेव मुख्याध्यापकमहोदयेन कृतं। पुनः एवं टिप्पणीपुस्तिकाः स्थापिताः, लेखन्यः स्थापिताः, पुनः इत्थमेव आचरितं। तदानीं 3 अवशिष्टाः, 2 न्यूनौ अभवत्। पुनः कालान्तरे एतदेव अनुवर्तितं। तदानीं सर्वेपि यथा मूल्यं लिखितं तथा मूल्यं तत्र योजयित्वा संस्थाप्य पुस्तिकां लेखनीं च स्वीकृत्य गतवन्तः। अस्माकं जीवने मूल्यानां विकासार्थं कथाः पठनीयाः। तदानीमेव अस्माकं व्यवहारेषु परिवर्तनम् आयाति, मूल्यानि परिवर्तितानि भवन्ति। अन्यथा अस्माकम् आचरणे, अस्माकं व्यवहारे परिवर्तनं नैव भवितुमर्हति। अतः एतादृशं परिवर्तनम् अस्माभिः कर्तव्यं। प्रत्यहं प्रत्यवेक्षेत नरश्चरितमात्मनः। किं मया दुष्कृतं कृतं, किं सुकृतम् आचरितम् इत्यादि अंशाः अस्माभिः प्रतिक्षणं विज्ञेयं वर्तते। अन्यथा अस्माकम् आचारस्य, अस्माकं व्यवहारस्य विषये अस्माभिः ज्ञातुमेव न शक्यते। एषा स्थितिः भवितुमर्हति। अतः अस्माकं व्यवहारेषु परिवर्तनं यदि आनेतव्यं तर्हि कथाग्रन्थाः एवम् अन्यविधसाहित्यानि अस्माभिः पठनीयानि। तदानीमेव अस्मासु आत्मविश्वासस्य जागरणं भवितुमर्हति। चित्रग्रीवकथा कथम् अस्माभिः कष्टकाले प्रवर्तितव्यम् इति बोधयति। मित्रस्य आवश्यकता, मित्रं कथं सहकरोति, अनेकाः कथाः वर्तन्ते। एतावता ह्यः आरभ्य एतावत्पर्यन्तम् अस्माभिः सह आसन् डाक्टर् उमामेश्वर महोदयः। अद्य व्याख्यानद्वयं प्रातः 1.5 घण्टाकालं यावत्, अधुनापि 1 घण्टाकालं यावत् व्याख्यानं डाक्टर् उमामेश्वर महोदयेन अत्र कृतं। डाक्टर् उमामहेश्वर महोदयानां कृते अहं हृदयेन कार्तज्ञम् अर्पयामि। एवं फलसमर्पणपुरस्सरं तेषां सत्कारम् अपि अहं करिष्यामि। तत्र
स्यूतः स्थापितः किल कुत्र? भवतां कृते निमेषद्वयं विश्रान्तिः दीयते, एकवारं गत्वा प्रत्यागच्छन्तु। डाक्टर् जनार्दन हेगडे महोदयाः सद्यः एव अत्र इमं प्रकोष्ठं प्राप्नुवन्ति, अतः शीघ्रं प्रत्यागच्छन्तु।